श्रीकृष्णशरणाष्टकम् द्विदलीकृतदृक्स्वास्य पन्नगीकृतपन्नगः कृषीकृतकृशानुश्च श्रीकृष्णः शरणं मम फलीकृतफलार्थी च कुत्सितीकृतकौरवः निर्वातीकृतवातारिः श्रीकृष्णः शरणं मम कृतार्ती कृतकुन्तीजः प्रपूतीकृतपूतनः कृता श्रीकृष्ण शरणं मम सुखी शङ्करी सुखीकृतसुधामाचा शङ्करीकृतशङ्करः सितीकृतसरीन्नाथ श्रीकृष्णशरणं ममा छलीकृतबलिर्दौर्यो निधनीकृतधेनुकः कन्दर्पी कृतकुब्जादिः श्रीकृष्णशरणं मम महेन्द्री कृतमाहेयः शिथिलीकृतमैथिलः आनन्दीकृतनन्दाव्यः श्रीकृष्णशरणं मम वाराकीकृतराकेशो विपक्षीकृतराक्षसः सन्तोषीकृतसद्भक्तः श्रीकृष्णः शरणं मम जरीकृतजरासन्दः कमलीकृतकार्मुकः प्रभ्रष्टिकृतभीष्मादिः श्रीकृष्णः शरणं मम श्रीकृष्णः शरणं ममाष्टकमिदं प्रोत्थाय यः सम्पठेत् स श्रीगोकुलनायकस्य पदवीम् संयाति भूमितले पश्यत्येव निरन्तरं तरणिजातीरस्तकेलिं प्रभो सम्प्राप्नोति तदीयतां प्रतिदिनं गोपीशतैरावृताम् इति श्रीकृष्णशरणाष्टकम् एकश्लोकी भागवतम् आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतापालनं हेतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम् एकश्लोके भारतम् आदौ पाण्डवधार्तराष्ट्रजननं लाक्षागृहे दाहनम् द्यूतस्त्रीहरणं वने विहरणं मत्स्यालये वर्तनं लीलागोग्रहणं रणे च विजयं सन्धिक्रियाब्जृम्बणम् पश्चाद्भीष्मसुयोदनाधिनिधनं हेतन्महाभारतम्